ॐ श्रीललिता महात्रिपुरसुन्दर्यै नमः। ॐ श्रीललिता महात्रिपुरसुन्दर्यै नमः। श्रीदुर्गा सप्तशती द्वितीयोऽध्यायः। ॐ नमश्चण्डिकायै। ॐ नमश्चण्डिकायै। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। अम्लानपङ्कजां मालां शिरस्युरसिचापराम् अददज्जलधिस्तस्यै पङ्कजञ्चातिशोभनम् अम्लानपङ्कजां मालां शिरस्युरसिचापराम् अददज्जलधिस्तस्यै पङ्कजञ्चातिशोभनम् हिमवान् वाहनं सिंहम् रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः अमायताति महता प्रतिशब्दो महानभूत् तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः
चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे समुद्राश्च च कम्पिरे चचालवसुधा चेलुः चचालवसुधा चेलुः सकलाश्च महीधराः सकलाश्च महीधराः चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुधा जयेति देवाश्च मुदा तामोचुः सिंहवाहिनीम् तामोचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनाम् तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः भक्तिनम्रात्ममूर्तयः जयेति देवाश्च मुदा तामोचुः सिंहवाहिनीम् जयेति देवाश्च मुदा तामोचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः श्रीजगदम्बार्पणमस्तु श्रीजगदम्बार्पणमस्तु।